श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डं प्रथमसर्गः। प्रविश्यतो महारण्यं दण्डकारण्यमात्मवान् रामः ददर्श दुर्दर्शः तापस आश्रममण्डलं कुशचीरपरिक्षिप्तं ब्राह्म्या लक्ष्म्या समावृतं यथा प्रदीप्तं दुर्दर्शं गगने सूर्यमण्डलं शरण्यं सर्वभूतानां सुसंमृष्ट अजिरं सदा मृगैः बहुभिः आकीर्णं पक्षिसङ्गैः समावृतं पूजितं च उपनृतं च नित्यम् अप्सरसां गणैः विशालैः अग्निशरणैः स्रग्भाण्डैरजिनैः कुशैः समिद्भिः तोयकल्कलशैः फलमूलैश्च शोभितम् अरण्यैश्च महावृक्षैः पुण्यैः स्वादुफलैर्वृतं बलिहोम अर्चितं पुण्यं ब्रह्मघोषनिनादितं पुष्पैश्च अन्यैः परिक्षिप्तं पद्मिन्या च स पद्मया फलमूल अशनैः दान्तैः चीरकृष्ण अजिन अम्बरैः सूर्यवैश्वानर आभैश्च पुराणैः मुनिभिः युतं पुण्यैश्च नियत आहारैः शोभितं परमर्षिभिः तद्ब्रह्मभवनप्रख्यं ब्रह्मघोषनिनादितं ब्रह्मविद्भिः महाभागैः ब्राह्मणैरुपशोभितं तद्दृष्ट्वा राघवः श्रीमान् तापस आश्रममण्डलम् अभ्यगच्छत् महातेजा विजयं कृत्वा महद्दनुः दिव्यज्ञान उपपन्नाः ते रामं दृष्ट्वा महर्षयः अभिजग्मुः तदा प्रीता वैदेहीं च यशस्विनी ते तु सोमम् इव उद्यन्तं दृष्ट्वा वै धर्मचारिणं लक्ष्मणं चैव दृष्ट्वा तु वैदेहीं च यशस्विनी मङ्गलानि प्रयुञ्जानाः प्रत्यगृह्णन् दृढव्रताः रूपसंहननं लक्ष्मीं सौकुमार्यं सुवेशता ददृशुः विस्मित आकाराः रामस्य वनवासिनः वैदेहीं लक्ष्मणं रामं नेत्रैः अनिमिषैः इव आश्चर्यभूतान् ददृशुः सर्वे ते वनवासिनः अत्र येनं हि महाभागाः सर्वभूतहिते रताः अतिथिं पर्णशालायां राघवं सन्निवेशयन् ततो रामस्य सत्कृत्य विधिना पावकोपमाः आजगृहु ते महाभागाः सलिलं धर्मचारिणः मङ्गलानि प्रयुञ्जानाः मुदा परमयायुधाः मूलं पुष्पं फलं सर्वम् आश्रमं च महात्मनः निवेदयित्वा धर्मज्ञाः ते तु प्राञ्जलयः अब्रुवन् धर्मपालः जनस्य अस्य शरण्यश्च महायशाः पूजनीयश्च मान्यश्च राजा दण्डधरः गुरुः इन्द्रस्य एवं चतुर्भागः प्रजा रक्षति राघव राजा तस्माद्वरान् भोगान् रम्यान् भुङ्क्ते नमस्कृतः ते वयं भवता रक्षा भवद्विषयवासिनः नगरस्थः वनस्थः वा त्वं नः राजा जनेश्वरः न्यस्तदण्डाः वयं राजन् जितक्रोधा जितेन्द्रियाः रक्षणीयाः त्वया शश्वत् गर्भभूताः तपोधनाः एवमुक्त्वा फलैर्मूलैः पुष्पैरन्यैश्च राघवं वन्यैश्च विविधाहारैः स लक्ष्मणमपूजयन् तथा अन्ये तापसाः सिद्धाः रामं वैश्वानरोपमाः न्यायवृत्ताः यथा न्यायं तर्पयामासुः ईश्वरम् इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे प्रथमसर्गः। सीतारामाभ्यां नमः। द्वितीयसर्गः। कृत आतिथ्यः अथ रामस्तु सूर्यस्य उदयनं प्रति आमन्त्र्य स मुनीन् सर्वान् वनमेव अन्वगाहत नानामृगगणाकीर्णं शार्दूलसेवितं ध्वस्तवृक्षलतागुल्मं दुर्दर्श सलिलाशयं निष्कूजमानशकुनिं जिल्लिकागणस्नादितं लक्ष्मण अनुचरः रामः वनमध्यं ददर्शः सीतया सह काकुत्स्थः तस्मिन् घोरमृगायुधे ददर्श गिरिशृङ्गावं पुरुषादं महास्वनं गम्भीर अक्षं महावस्त्रं विकटोदरं बीभत्सं विषमं दीर्घं विकृतं घोरदर्शनं वसानं चर्मवैयाग्रं वसार्द्रं रुधिर उच्छितं त्रासनं सर्वभूतानां व्याधित आस्यम् इव अन्तकं त्रीन् सिंहांश्चतुरः व्याघ्रान् द्वौ वृकौ पृषतान् दश स विषाणं वसादिग्धं गजस्य च शिरोमहत अवसज्यायसे शूले वीनदन्तं महास्वनं स रामं लक्ष्मणं चैव सीतां दृष्ट्वा च मैथिलीं
अभ्यधावत् सुसंकृतः प्रजाकालैव अन्तकः स कृत्वा भैरवं नादं चालयन्निव मेदिनी अङ्केन आदाय वैदेहीम् अपक्रम्य तदा अब्रवीत् युवां जटाचीरधरौ रभसा भार्यौ क्षीणजीवितौ प्रविष्टौ दण्डकारण्यं शरचाप असि पाणिनौ कथं तापसयोः वां च वासः प्रमदया सह अधर्मचारिणौ पापौ कौ युवां मुनिदूषकौ अहं वनमिदं दुर्गं विराधो नाम राक्षसः चरामि स आयुधः नित्यं ऋषिमांसानि भक्षयन् इयं नारी वरारोहा मम भार्या भविष्यति युवयोः पापयोश्च अहं पास्यामि रुद्रं मृधे तस्य एवं ब्रुवतः दुष्टं विराधस्य दुरात्मनः श्रुत्वा स गर्वितं वाक्यं सम्भ्रान्ता जनकात्मजा सीता वेपित उद्वेगात् प्रवाते कदलीयथा तां दृष्ट्वा राघवः सीतां विराध अंकगतां शुभाम् अब्रवीद् लक्ष्मणं वाक्यं मुखेन परिशुष्यता पश्य सौम्य नरेन्द्रस्य जनकस्य आत्मसम्भवां मम भार्यां शुभ आचारां विराध अंके प्रवेशिताम् अत्यन्तं सुखसमृद्धां राजपुत्रीं यशस्विनी यद् अभिप्रेतमस्मासु प्रियं वरवृत्तं च यत् कैकेय्याः तु सुसंवृत्तं क्षिप्रमध्यैव लक्ष्मण या न तुष्यति राज्येन पुत्रार्थे दीर्घदर्शिनी यया अहं सर्वभूतानां प्रियः प्रस्थापितः वनम् अद्य इदानीं स कामा सा या माता मध्यमा मम परस्पर्शात् वैदेह्याः न दुःखतरम् अस्ति मे पितुः विनाशात् सौमित्रे स्वराज्यहरणात् तथा इति ब्रुवति काकुस्ते बाष्पशोकपरिप्लुतः अब्रवीद् लक्ष्मणः क्रुद्धः रुद्धः नागैव श्वसन् अनाथ इव भूतानां नाथः त्वं वासवोपमः मया प्रेष्येण काकुस्थ किमर्थं प्रत्यप्यसे शरेण निगतस्य अद्य मया क्रुद्धेन रक्षसः विराधस्य गत असोः हि मही पास्यति शोणितं राज्यकामे मम क्रोधः भरतेयो बभूवः तं विराधे विमोक्ष्यामि वज्रमिव अचले मम भुजबलवेगवेगितः पततु शरो अस्य महा उरसी व्यपनयतु तनोश्च जीवितं पततु ततश्च महीं विगूर्णितः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे द्वितीयसर्गः सीतारामाभ्यां नमः तृतीयसर्गः अत उवाच पुनर्वाक्यं विराधः पूरयन् वनं पृच्छतः मम हि ब्रूतं कौ युवां क्व गमिष्यतः तमुवाच ततो राम राक्षसं ज्वलित आननं पृच्छन्तं सुमहातेजा विश्वाकुकुलम् आत्मनः क्षत्रियौ वृत्तसम्पन्नौ विद्दीनौ वनगोचरौ त्वां तु वेदितुमिच्छावः कः त्वं चरसि दण्डकान् तमुवाच विराधः तो रामं सत्यपराक्रमं हन्त वक्ष्यामि ते राजन् निबोध मम राघव पुत्रः किल जवस्य अहं माता मम शतह्रदा विराध इति मामाहुः पृथिव्यां सर्वराक्षसाः तपसा च अभिसम्प्राप्ता ब्रह्मणः हि प्रसादजा शस्त्रेण अवद्यता लोके अच्छेद्य अभेद्यत्वम् एव च उत्सृज्य प्रमदां येनाम् अपेक्षौ यथा आगतं त्वरमाणौ पलाय एतां न वां जीवितम् आददे तं रामः प्रत्युवाच इदं कोपसंरक्तलोचनः राक्षसं विकृत आकारं विराधं पापचेतसं क्षुद्रदिग्ध्वां तु हीनार्थं मृत्युम् अन्वेषसे ध्रुवं रणे प्राप्स्यसि सन्तिष्ठ न मे जीवन विमोक्ष्यसे ततः राज्यं धनुकृत्वा रामः सुनिशितान् शरान् ततः सज्यं धनुकृत्वा रामः सुनिशितान् शरान् सुशीघ्रम् अभिसन्धाय राक्षसं निजगानः धनुषाज्य ज्यागुणवथा सप्तबाणान् मुमोचः रुक्मपुङ्कान् महावेगान् सुपर्ण अनिलतुल्यगान् ते शरीरं विराधस्य भित्त्वा बर्हिणवाससः निपेतगो शोणिता दिग्धा धरण्यां पावकोपमाः स विद्धः अन्यस्य वैदेहीं शूलमुद्यम्य राक्षसः अभ्यद्रवत्सु संक्रुद्धः तदा रामं स लक्ष्मणं निसा विनद्य महानादं शूलं शक्रध्वजोपमं प्रगृह्य शोभत तदा व्यात्त आनन इव अन्तकः अत तौ भ्रातरौ दीप्तं शरवर्षं वर्षतुः विराधे राक्षसे तस्मिन् कालान्तकयमोपमौ स प्रहस्य महारौद्रः
स्थित्वा जृम्बत राक्षसः जृम्बमाणस्य ते बाणाः कायात् निष्पेतुः आशुगाः स्पर्शातु वरदानेन प्राणान् संरोध्य राक्षसः विराधः शूलमुद्यम्य राघवो अभ्यधावत तच्छूलं वज्रसङ्काशं गगने ज्वलनोपमं द्वाभ्यां शराभ्यां चिच्चेब रामः शस्त्रभृताम्बरः तद्रामविशिकैः चिन्नं शूलं तस्य अपतद्भुवि पपाद अशनिना छिन्नं मेरोः इव शिलातलं तौ खड्गौ क्षिप्रमुद्यम्य कृष्णसर्पौ इव उद्यतौ तूर्णम् आपेतुः तस्य तदा प्रहरतां बलात् स वद्यमानः सुभृशं भुजाभ्यां परिगृह्य तौ अप्रक्रम्यौ नरव्याघ्रौ रौद्र प्रस्तातुम् ऐच्छत तस्य अभिप्रायमाज्ञाय रामः लक्ष्मणमब्रवीत् वहतु अयम् अलं तावत् पता अनेन तु राक्षसः यथा च इच्छति सौमित्रे तथा वहतु राक्षसः अयमेव हीनः पन्था येन याति निशाचरः स तु स्वबलवीर्येण समुच्छिप्य निशाचरः बालौ इव स्कन्दद्गतौ चकार अतिबलोत्ततः तौ आरोप्य ततः स्कन्दं राघवो रजनीचरः विराधः निनदन् घोरं जगाम अभिमुखः वनं महामेघनिभं प्रविष्टः द्रुमैः मखद्भिः विविधैः उपयतं नानाविधैः पट्टिकुलैः विचित्रं शिवायुधं व्यालमृगैः विकीर्णम् इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे तृतीयः सर्गः। सीतारामाभ्यां नमः। चतुर्थः सर्गः। हिरण्यमाणौ तु काकुस्थौ दृष्ट्वा सीतारघूतमौ उच्चैस्वरेण सुक्रोश प्रगृह्य सुमहाभुजौ एष दाशरथी रामः सत्यवान् शीलवान् शुचिः रक्षसा रौद्ररूपेण ह्रियते सख लक्ष्मणः मां वृक्षा भक्षयिष्यन्ति शार्दूलद्वीपिनः तथा मां हर उत्सृज काकुस्थौ नमस्ते राक्षसोत्तम तस्याः तद्वचनं श्रुत्वा वैदेह्याः रामलक्ष्मणौ वेगं प्रचक्रतुः वीरौ वदे तस्य दुरात्मनः तस्य रौद्रस्य सौमित्रिः सव्यं बाहुं भवञ्जः रामः तु दक्षिणं बाहुं तरसा तस्य रक्षसः स भग्नबाहुः संविघ्नः पपात आशु विमूर्छितः धरण्या मेघसङ्काशः वज्रभिन्नैव अचलः मुष्टिभिः बाहुभिः पद्भिः सूदयन्तौ तु राक्षसम् उद्यम्य च अपि येनं स्तण्डिले निष्पिपेशतुः स विद्धौ बहुभिः बाणैः खड्गाभ्यां च परिच्छतः निष्पिष्टः बहुधा भूमौ न ममारस राक्षसः तं प्रेक्ष्य रामः सुभृशम् अवध्यम् अचलोपमं भयेषु अभयदः श्रीमान् इदं वचनमब्रवीत् तपसा पुरुषव्याघ्रराक्षसो अयं न शक्यते शस्त्रेण युधि निर्जेतुं राक्षसं निकनावहे कुञ्जरस्य इव रौद्रस्य राक्षसस्य अस्य लक्ष्मण वने अस्मिन् सुमहच्छोभ्रं खन्यतां रौद्रवर्चसः इत्युक्त्वा लक्ष्मणं रामः प्रदरः खन्यतामिति तस्थौ विराधमाक्रम्य कण्ठे पादेन वीर्यवान् तच्छ्रुत्वा राघवेण उक्तं राक्षसः प्रश्रितं वचः इदं प्रोवाच काकुस्थं विराधः पुरुषर्षभं हतोऽयं पुरुषव्याघ्रशक्रतुल्यबलेन वै मया तु पूर्वं त्वं मोहात् न ज्ञातः पुरुषर्षभ कौसल्या सुप्रजाः तात रामः त्वां विदितो मया वैदेही च महाबाहा लक्ष्मणश्च महायशाः अभिशापातहं घोरां प्रविष्टः राक्षसीं तनुं तुम्बुरुः नाम गन्धर्वः शप्तः वैश्रवणेन हि प्रसाद्यमानश्च मया सह अब्रवीत् मां महायशाः यदा दाशरथी रामः त्वां वदिष्यति संयुगे तदा प्रकृतिमापन्नः भवान् स्वर्गं गमिष्यति अनुप्रस्थीयमानः मां सह क्रुद्धः व्याजहारः इति वैश्रवणः राजा रम्भा आसक्तम् उवाचः तव प्रसादात् मुक्तः अहं अभिपाशापात् सुदारुणात् भुवनं स्वं गमिष्यामि स्वस्ति वः अस्तु परन्तप इतो वसति धर्मात्मा शरभङ्गः प्रतापवान् अदि अर्धयोजने तात महर्षि सूर्यसन्निभः तं क्षिप्रम् अभिगच्छ त्वं स ते श्रेयः अभिदास्यति अवटे चापि मां राम निक्षिप्य कुशली व्रज रक्षसां गतसत्त्वानां एष धर्मः सनातनः अवटे ये
निधीयन्ते तेषां लोकाः सनातनाः। एवमुक्त्वा तु काकुत्स्थं विराधः शरपीडितः बभूव स्वर्गसम्प्राप्तः न्यस्तदेकः महाबलः। तच्छ्रुत्वा राघवः वाक्यं लक्ष्मणं व्याधिदेशः कुञ्जरस्य इव रौद्रस्य राक्षसस्य अस्य लक्ष्मण वने अस्मिन् सुमहान् शुभ्रः कन्यतां रौद्रकर्मणः इत्युक्त्वा लक्ष्मणं रामः प्रदरः कन्यताम् इति तस्थो विराधमाक्रम्य कण्ठे पादेन वीर्यवान् ततः कनित्रमादाय लक्ष्मणः शुभ्रमुत्तमम् अकनत् पार्श्वतस्तस्य विराधस्य महात्मनः तं मुक्तकण्ठमुक्षिप्य शङ्कुकर्णमहास्वनं विराधं प्राक्षिपन् शुभ्रे नदन्तं भैरवस्वनं तमाहवे दारुणम् आशुविक्रमौ स्थिरौ उभौ संयति रामलक्ष्मणौ मुदान्वितौ शिक्षिपतुः भयावहं नदन्तमुक्षिप्य बलेन राक्षसम् अवध्यतां प्रेक्ष्य महासुरस्य तौ शिधेन शस्त्रेण तदा नरशभौ समर्थ्य च अत्यर्थं विशारदौ उभौ बिले विराधस्य वदं प्रचक्रतुः स्वयं विरादेन हि मृत्युमात्मनः प्रसह्य रामेण यथा अर्थम ईप्सितः निवेदितः काननचारिणा स्वयं न मे वधः शस्त्रकृतः भवेतिति तदेव रामेण निशम्य भाषितं कृतामतिः तस्य बिलप्रवेशने बिलं च तेन अतिबलेन रक्षसा प्रवेशमानेन वनं विनादितं प्रकृष्टरूपौ इव रामलक्ष्मणौ विराधम् उर्व्यां प्रधरे निपात्यतं ननन्दतुः भीतभयौ महावने शिलाभिः अन्तर्ददतुश्च राक्षसं ततस्तु तौ काञ्चन चित्रकार्मुकौ निहत्य रक्षः परिगृह्य मैथिलीं विजहृतुः तौ मुदितौ महावने दिवि स्थितौ चन्द्रदिवाकरौ इव इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे चतुर्थः सर्गः। सीतारामाभ्यां नमः। पञ्चमः सर्गः। हत्वा तं भीमबलं विराधं राक्षसं वने ततः सीतां परिष्वज्य समाश्वास्य च वीर्यवान् अब्रवीद् भ्रातरं रामः लक्ष्मणं दीप्ततेजसं कष्टं वनमिदं दुर्गं न च स्मः वनगोचराः अभिगच्छामहे शीघ्रं शरभङ्गं तपोधनम् आश्रमं शरभङ्गस्य राघवः अभिजगामः तस्य देवप्रभावस्य तपसा भावितात्मनः समीपे शरभङ्गस्य ददर्श महदद्भुतं विभ्राजमानं वपुषा सूर्यवैश्वानरप्रभं रथप्रवरमारूढम् आकाशे विबुध अनुगम् असंस्पृशन्तं वसुधां ददर्श विबुधेश्वरं संप्रभाभरणं देवं वीरज अम्बरधारिणं तद्विदैः एव बहुभिः पूज्यमानं महात्मभिः हरितैः वाजिभिः युक्तम् अन्तरिक्षगतं रथं ददर्श अदूरतः तस्य तरुण आदित्यसन्निभं पाण्डुर अभ्रगणप्रख्यं चन्द्रमण्डलसन्निभम् अपश्यद्विमलं छत्रं चित्रमाल्य उपशोभितं चामरव्यजने च अग्र्ये रुक्मदण्डे महादने गृहीते वरनारीभ्यां दूयमाने च मूर्धने गन्धर्व अमरसिद्धाश्च बहवः परमर्षयः अन्तरिक्षगतं देवं गीर्भिः अग्रयाभिः ईडयन् सह सम्भाषमाणे तु शरभङ्गेन वासवे दृष्ट्वा शतक्रतुं तत्र रामः लक्ष्मणम् अब्रवीत् रामोऽतरथमुद्दिश्य भ्रातुः दर्शयत अद्भुतम् अर्चिष्मन्तं श्रियाजुष्टम् अद्भुतं पश्य लक्ष्मण प्रतपन्तम् इव आदित्यम् अन्तरिक्षगतं रथम् एहयाः पुरुहूतस्य पुरा शक्रस्य नः श्रुताः अन्तरिक्षगता दिव्याः ते इमे हरयः ध्रुवम् इमे च पुरुषव्याघ्र ये तिष्ठन्ति अभितः दिशं शतं कुण्डलिनः युवानः खड्गपाणयः विस्तीर्णविपुलवरस्काः परिग आयतबाहवः शोण अंशुवसनाः सर्वे व्याघ्रा इव दुरासदाः उरोदेशेषु सर्वेषां हाराज्वलनसन्निभाः रूपं बिभ्रति सौमित्रे पञ्चविंशतिवार्षिकम् एतद्धि किल देवानां वयः भवति नित्यदा यथा इमे पुरुषव्याघ्राः दृश्यन्ते प्रियदर्शनाः इह एव सह वैदेह्याः
सह वैदेह्या मुहूर्तं तिष्ठ लक्ष्मण यावज्जानामि अहं व्यक्तं कः एष द्युतिमान् रथे तमेव मुक्त्वा सौमित्रिम् इह एव स्थीयतामिति अभिचक्राम काकुत्स्थः शरभङ्ग आश्रमं प्रति ततः सम् अभिगच्छन्तं प्रेक्ष्य रामं शचीपतिः शरभङ्गम् अनुज्ञाप्य विबुधान् इदमब्रवीत् इह उपयाति असौ रामः यावत् मां न अभिभाषते निष्ठां नयत तावत्तु ततः मां द्रष्टुम् अर्हति जितवन्तं कृतार्थं हि तदा अहम् अचिरात् इमं कर्म हि अनेन कर्तव्यं महत् अन्यैः सुदुष्करम् अत वज्रीतम् आमन्त्र्य मानयित्वा च तापसं रथेन हययुक्तेन ययौ दिवमरिन्दमः प्रयाते तु सहस्राक्षे राघवः सपरिच्छदः अग्निहोत्रम् उपासीनं शरभङ्गम् उपागमत् तस्य पादौ च संगृह्य रामः सीता च लक्ष्मणः निषेधुः तदनुज्ञाताः लब्धवासा निमन्त्रिताः ततः शोक उपयानं तु पर्यपृच्छत राघवः शरभङ्गश्च तत्सर्वं राघवाय नवेदयत् मामेष वरदः राम ब्रह्मलोकं निनीशति जितम् उग्रेण तपसा दुष्प्रापम् अकृतात्मभिः अहं ज्ञात्वा नरव्याघ्रवर्तमानमदूरतः ब्रह्मलोकं न गच्छामि त्वाम् अदृष्ट्वा प्रिय अतिथिं त्वया अहं पुरुषव्याघ्रधार्मिकेण महात्मना समागम्य गमिष्यामि त्रिदिवं च अवरं परम् अक्षया नरशार्दूलजिता लोकाः मया शुभाः ब्राह्म्याश्च नाकपुष्ट्याश्च प्रतिगृह्णीष्व मामकान् एवं मुक्तः नरव्याघ्रः सर्वशास्त्रविशारदः ऋषिणा शरभङ्गेन राघवः वाक्यमब्रवीत् अहमेव आहरिष्यामि सर्वान् लोकान् महामुने आवासं तु अहमिच्छामि प्रदिष्टम् इह कानने राघवेण एव मुक्तस्तु शक्रतुल्यबलेन वै शरभङ्गः महाप्राज्ञः पुनरेव अब्रवीद्वचः इह राम महातेजाः सुतीक्ष्णः नाम धार्मिकः वसति अरण्ये नियतः सते श्रेयो विदास्यति सुतीक्ष्णम् अभिगच्छत्वं शुचौ देशे तपस्विनं रमणीये वनोद्देशे सते वासं विदास्यति इमां मन्दाकिनीं राम प्रतिस्रोताम् अनुव्रज नदीं पुष्प उडुपवहां ततस्तत्र गमिष्यसि एष पन्था नरव्याघ्रमुहूर्तं पश्यतात मां यावज्जहामि गात्राणि जीर्णां त्वचम् इव उरगः ततो अग्निं समादाय कृत्वा च आज्येन मन्त्रवत् शरभङ्गः महातेजाः प्रविवेश हुताशनं तस्य रोमाणि केशां च तदा वह्निमहात्मनः जीर्णां त्वचं तद् अस्तीनि यच्च मांसं च शोणितं स च पावकसङ्काशः कुमारः समपद्यथ उत्थाय अग्निचयात् तस्मात् शरभङ्गः व्यरोचत स लोकान् आहित अग्नीनां ऋषीणां च महात्मना देवानां च व्यतिक्रम्य ब्रह्मलोकं व्यरोहत स पुण्यकर्मा भुवने द्विजर्षभः पितामहं स अनुचरं ददर्शः पितामहश्चापि समीक्ष्य तं द्विजं ननन्द सुस्वागतम् इति उवाचः। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे पञ्चमसर्गः। सीतारामाभ्यां नमः। षष्ठसर्गः। शरभङ्गे द्रिवं प्राप्ते मुनिसङ्गाः समागताः अभ्यगच्छन्तकाकुत्स्थं रामं ज्वलिततेजसं वैकानसाः बालकिल्याः सम्प्रक्षालाः मरीचिपाः अश्मकुट्टाश्च बहवः पत्राः राष्ट्रतापसाः दन्त उलूकलिनश्चैव तथैव उन्मज्जकाः परे गात्रशय्या अशय्याश्च तथैव अनवकाशिकाः मुनयः सलिलाहाराः वायुभक्षाः तथा अपरे आकाशनिलयाश्चैव तथा स्तण्डिलशायिनः तथा ऊर्ध्ववासिनः दान्ताः तथा आर्द्रपटवाससः स जपाश्च तपोनिष्ठाः तथा पञ्चतपो अन्विताः सर्वे ब्राह्म्याः श्रिया युक्ताः दृढयोगसमाहिताः शरभङ्ग आश्रमे रामम् अभ्यग्मुहुश्च तापसाः अभिगम्य च धर्माज्ञा रामं धर्मभृताम्बरम् ऊचुः परमधर्मज्ञं ऋषिसङ्गाः समागताः त्वामिक्ष्वाकुकुलस्यास्य पृथिव्याश्च महारथः प्रधानश्चापि नाथश्च देवानां मघवानिव विश्रुतः त्रिषु लोकेषु यशसा विक्रमेण च पितृव्रतत्वं सत्यं च त्वयि धर्मश्च पुष्कलः त्वामासाद्य महात्मानं धर्मज्ञं धर्मवत्सलम्
अर्थित्वात् नाथ भक्ष्यामः तच्च नः क्षन्तुमर्हसि अधर्मः सुमहान्नाथ भवेत् तस्य तु भूपतेः यो हरेत् बलिषड्भागं न च रक्षति पुत्रवत् युञ्जानः स्वानिव प्राणैः इष्टान् सुतानिव नियुक्तः सदा रक्षन् सर्वान् विषयवासिनः प्राप्नोति शाश्वतीं रामकीर्तिं च बहुभाषवार्षिकं ब्रह्मणः स्थानम् आसाद्य तत्र चापि महीयते यत्करोति परं धर्मं मूलफल अशनः तत्र राज्ञः चतुर्भागः प्रजाधर्मेण रक्षतः सोऽयं ब्राह्मणभूयिष्ठः वानप्रस्थगणः महान् त्वन्नाथः अनाथवत् राम राक्षसैः हन्यते भृशं ये हि पश्य शरीराणि मुनीनां भावितात्मनां हतानां राक्षसैः घोरैः बहूनां बहुधा वने पम्पानदीनिवासानाम् अनुमन्दाकिनीमपि चित्रकूट आलयानां च क्रियते कथनं महत् एवं वयं न मृष्यामः विप्रकारं तपस्विनां क्रियमाणं वने घोरं रक्षोभिः भीमकर्मभिः ततस्त्वां शरणार्थं च शरण्यं समुपस्थिताः परिपालयनः राम वध्यमानान् निशाचरैः परा त्वत्तः गतिः वीर पृथिव्यां न उपपद्यते परिपालयनः सर्वान् राक्षसेभ्यो नृपात्मज एतच्छ्रुत्वा तु काकुत्स्थः तापसानां तपस्विनाम् इदं प्रोवाच धर्मात्मा सर्वानेव तपस्विनः न एवमर्हत मां वक्तुम् आज्ञाप्यः अहं तपस्विनां केवलेन एव स्वकार्येण प्रवेष्टव्यं वनं मया विप्रकारम् अपाकृष्टुं राक्षसैः भवताम् इमं पितुः तो निर्देशकरः प्रविष्टः अहम् इदं वनं भवतामर्थसिद्ध्यर्थम् आगतो अहं यदृच्छया तस्य मे अयं वने वासः भविष्यति महाफलः तपस्विनां रणे शत्रून् हन्तुमिच्छामि राक्षसान् पश्यन्तु वीर्यं ऋषयः स भ्रातुः मे तपोधनाः दत्त्वा वरं चापि तपोधनानां धर्मे सिद्धात्मा सह लक्ष्मणेन तपोधनेन धनैः च अपि सहार्यदत्तः सुतीक्ष्णम् एव अभिजगाम वीरः इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे षष्ठ सर्गः सीतारामाभ्यां नमः सप्तम सर्गः रामस्तु सहितः भ्रात्रा सीतया च परन्तप सुतीक्ष्णस्य आश्रमं पदं जगाम सह तैः द्विजैः स गत्वा दूरमध्वानं नदीः तीर्त्वा बहूदकाः ददर्श विमलं शैलमहामेरुमिव उन्नतं तद इक्ष्वाकुवरौ सततं विविधैः द्रुमैः काननं तौ विविशितुः सीतया सह राघवो प्रविष्टः तु वनं घोरं बहुपुष्पफलद्रुमं ददर्श आश्रममेकान्ते क्षीरमाला परिष्कृतं तत्र तापसम् आसीनं मलपङ्कजधारिणं रामः सुतीक्ष्णं विधिवत् तपोधनम् अभाषत रामो अहम् अस्मि भगवन् भवन्तं द्रष्टुमागतः तस्मात् अभिवदः धर्मज्ञ महर्षे सत्यविक्रम स निरीक्ष्य ततो धीरः रामं धर्मभृतां वरं समाश्लिष्य च बाहुभ्याम् इदं वचनमब्रवीत् स्वागतं ते रघुश्रेष्ठ राम सत्यभृताम्बर आश्रमो अयं त्वया आक्रान्तः स नाथ इव साम्प्रतं प्रतीक्षमाणः त्वामेव आरोहे अहं महायशः देवलोकं इतः वीर देहं त्यक्त्वा महीतले चित्रकूटम् उपादाय राज्यभ्रष्टो असि च मे श्रुतः इह उपायातः काकुत्स्थ देवराजः शतक्रतुः उपागम्य च मे देवः महादेव सुरेश्वरः सर्वान् लोकान् जितान् आह मम पुण्येन कर्मणा तेषु देवर्षिजुष्टेषु जितेषु तापसा मया मत्प्रसादात् स भार्यः त्वं विहरस्व स लक्ष्मणः तम् उग्रतपसं दीप्तं महर्षिं सत्यवादिनं प्रत्युवाच आत्मवान् रामः ब्रह्माण्डम् इव वासवः अहमेव आहरिष्यामि स्वयं लोकान् महामुने आवासं तु अहम् इच्छामि प्रतिष्ठम् इह कानने भवान् सर्वत्र कुशलः सर्वभूतहिते रतः आख्यातं शरभङ्गेन गौतमेन महात्मना एवमुक्तस्तु रामेण महर्षिलोकविश्रुतः अब्रवीत् मधुरं वाक्यं हर्षेण महतायुतः अयमेव आश्रमः राम गुणवान् रम्यताम् इति ऋषिसङ्ग अनुचरितः सदा मूलफलैः युतः इमम् आश्रमम् आगम्य मृगसङ्गाः महीयसः
अहता प्रतिगच्छन्ति लोभयित्वा अक्तोभयाः न अन्यः दोषः भवेदत्र मृगेभ्यः अन्यत्र विद्धि वै तच्छ्रुत्वा वचनं तस्य महर्षेः लक्ष्मण अग्रजः उवाच वचनं धीरः विगृह्य स शरं धनुः तान् अहं सुमहाभाग मृगसङ्गान् समागतान् हन्यां निशितधारेण शरेण आनत पर्वणा भवान् तत्र अभिषज्येथ किं स्यात् कृष्णतरं ततः एतस्मिन् आश्रमे वासं चिरं तु न समर्थये तमेवम् उक्त्वा उपरमं रामः सन्ध्याम् उपागमत् अन्वास्य पश्चिमां सन्ध्यां तत्र वासम् अकल्पयत् सुतीक्ष्णस्य आश्रमे रम्ये सीतया लक्ष्मणेन च ततः शुभं तापसयोग्यम् अन्नं स्वयं सुतीक्ष्णः ऋषभाभ्यां ताभ्यां सुसत्कृत्य ददौ महात्मा सन्ध्यानिवृत्तौ रजनीं समीक्ष्य सीता इत्याशे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये आरण्यकाण्डे सप्तमः सर्गः सीतारामाभ्यां नमः। अष्टमः सर्गः रामस्तु सह सौमित्रिः सुतीक्ष्णेन अभिपूजितः परिणाम्य दिशां तत्र प्रभाते प्रत्यबुध्यथ उत्थाय च यथा कालं राघवः सह सीतया उपस्पृश्य सुशीतेन तोयेन उत्फलगन्धिना अथ ते अग्निं सुरांश्चैव वैदेही रामलक्ष्मणौ काल्यं विधिवत् अभ्यर्च्य तपस्वी शरणे वने उदयन्तं दिनकरं दृष्ट्वा विगतकल्मषाः सुतीक्ष्णम् अभिगम्य इदं श्लक्ष्णं वचनम् अब्रुवन् सुकोशिता स्म भगवन्तस्त्वया पूज्येन पूजिताः अपृच्छामः प्रयास्यामः मुनयः त्वरयन्ति नः त्वरामहे वयं द्रष्टुं कृष्णम् आश्रममण्डलं ऋषीणां पुण्यशीलानां दण्डकारण्यवासिनाम् अभ्यज्ञातुमिच्छामः सह येभिः मुनिपुङ्गवैः धर्मनित्यैः तपोदान्तैः विशिखैरिव पावकैः विशह्य आतपः यावत् सूर्यः न अतिविराजते अमार्गेण आगतां लक्ष्मीं प्राप्य इव वर्जितः तावदिच्छामहे गन्तुम् इत्युक्त्वा चरणौ मुनेः ववन्दे सह सौमित्रिः सीतया सह राघवः तौ संस्पृशन्तौ चरणौ उत्थाप्य मुनिपुङ्गवः गाढमाश्लिष्य सस्नेहम् इदं वचनमब्रवीत् अरिष्टं गच्छ पन्तानं रामसौमित्रिणा सह सीतया च अनया सार्धं छायया इव अनुवृत्तया पश्य आश्रमपदं रम्यं दण्डकारण्यवासिनां येषां तपस्विनां वीर तपसा भावितात्मनां सुप्राज्य फलमूलानि पुष्पितानि वनानि च प्रशस्तमृगयूथानि शान्तपक्षिगणानि च पुल्लपङ्कजकण्ठानि प्रसन्नसलिलानि च कारण्डवविकीर्णानि तटकानि सरांसि च द्रक्ष्यसे रम्याणि गिरिप्रस्रवणानि च रमणीयानि अरण्यानि मयूर अभिरुतानि च गम्यतां वत्स सौमित्रे भवानपि च गच्छतु आगन्तव्यं च ते दृष्ट्वा पुनरेव आश्रमं प्रति एवमुक्तः तथा इति उक्त्वा काकुत्स्थः सह लक्ष्मणः प्रदक्षिणं मुनिं कृत्वा प्रस्थातुमुपचक्रमे ततः शुभतरे तूणी धनुषी च आयते क्षणः ददौ सीता तयोः भ्रात्रोः खड्गौ च विमलौ ततः आबद्य च शुभे तूणी चापे च आदाय सस्वने निष्क्रान्तौ आश्रमात् गन्तुम् उभौ तौ रामलक्ष्मणौ शीघ्रं तौ रूपसम्पन्नौ अनुजा अनुज्ञातौ महर्षिणा प्रस्थितौ धृतचाप आसीत् सीतया सह राघवौ इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे अष्टमः सर्गः सीतारामाभ्यां नमः। नवमः सर्गः सुतीक्ष्णेन अभ्यनुज्ञातं प्रस्थितं रघुनन्दनं हृद्यया स्निग्धया वाचा भर्तारमिदमब्रवीत् अधर्मं तु सुसूक्ष्मेण विधिना प्राप्यते महान् निवृत्तेन च शक्यो अहं व्यसनात् कामजात् इह
त्रीणि एव व्यसनानि अत्र कामजानि भवन्ति उत मिथ्यावाक्यं तु परमं तस्मात् गुरुतरौ उभौ परदार अभिगमनं विना वैरं च रौद्रता मिथ्यावाक्यं न ते भूतं न भविष्यति राघव कुतो अभिलषणं स्त्रीणां परेषां धर्मनाशनं तव नास्ति मनुष्येन्द्र च न च अभूत् ते कदाचन मनसि अपि तथा राम न च एतद्विद्यते क्वचित् स्वदारनिरतश्चैव नित्यमेव नृपात्मज धर्मिष्ठः सत्यसन्धश्च पितुः निदेशकारकः त्वयि धर्मश्च सत्यं च त्वयि सर्वं प्रतिष्ठितं तच्च सर्वं महाभागो वाक्यं वोढुं जितेन्द्रियैः तव वश्येन्द्रियत्वं च जानामि शुभदर्शन तृतीयं यदिदं रौद्रं परप्राण अभिहिंसनं निर्वैरं क्रियते मोहात् तच्च ते समुपस्थितं प्रतिज्ञातः त्वया वीरदण्डकारण्यवासिनां ऋषीणां रक्षणार्थाय वदः संयति रक्षसाम् एतन्निमित्तं च वनं दण्डका इति विश्रुतं प्रस्थितः त्वं सह भ्रात्रा धृतबाणशरासनः ततः त्वां प्रस्थितं दृष्ट्वा मम चिन्ताकुलं मनः त्वद्वृत्तं चिन्तयन्त्या वै भवेत् निःश्रेयसंहितं न हि मे रोचते वीरगमनं दण्डकान् प्रति कारणं तत्र वक्ष्यामि वदन्त्याः श्रूयतां मम त्वं हि बाणधनुष्पाणिः भ्रात्रा सह वनं गतः दृष्ट्वा वनचरान् सर्वान् कच्चित् कुर्याः शरव्ययं क्षत्रियाणाम् इह धनुः हुताशस्य इन्धनानि च समीपतः स्थितं तेजोबलम् उच्छ्रयते भृशं पुरा किल महाबाहो तपस्वी सत्यवान् शुचिः कस्मिंश्चित् अभवत् पुण्ये वने रतः मृगद्विजे तस्य एव तपसः विघ्नं कर्तुम् इन्द्रः शचीपतिः खड्गपाणिः अथ अगच्छत् आश्रमं भटरूपदृक् तस्मिन् तद् आश्रमपदे निहितः खड्गः उत्तमः न न्यासविधिना दत्तः पुण्ये तपसि तिष्ठतः स तच्छत्रम् अनुप्राप्य शस्त्रम् अनुप्राप्य न्यासरक्षणतत्परः वने तु विचरति एष रक्षन् प्रत्ययमात्मनः यत्र गच्छति उपादातुं मूलानि च फलानि च न विना याति तं खड्गं न्यासरक्षणतत्परः नित्यं शस्त्रं परिवहन् क्रमेण च तपोधनः चकार रौद्रीं स्वां बुद्धिं त्यक्त्वा तपसि निश्चयं ततः रौद्राभिरतः प्रवृत्तः अधर्मकर्षितः तस्य शस्त्रस्य संवासात् जगाम नरकं मुनिः एवमेतत् पुरावृत्तं शस्त्रसंयोगकारणम् अग्निसंयोगवत् हेतुः शस्त्रसंयोग उच्यते स्नेहात् बहुमानात् च स्मारये त्वां नु शिक्षये न कथञ्चन सा कार्या गृहीतधनुषा त्वया बुद्धिः वैरं विना हन्तुं राक्षसान् दण्डकाश्रितान् अपराधं विना हन्तुं लोको वीर न मन्यते क्षत्रियाणां तु वीराणां वनेषु नियतात्मनां धनुषा कार्यमेतावद् आर्थानाम् अभिरक्षणं क्व च शस्त्रं क्व च वनं क्व च क्षात्रं तपः क्व च व्याविद्धम् इदम् अस्माभिः देशधर्मस्तु पूज्यताम् कदर्यकलुषा बुद्धिः जायते शस्त्रसेवनात् पुनर्गत्वा तु अयोध्यायां क्षत्रधर्मं चरिष्यसि अक्षया तु भवेत् प्रीतिः श्वशुरयोः मम यदि राज्यं हि सन्न्यस्य भवेः त्वं निरतो मुनिः धर्मादर्थम् अर्थः प्रभवति धर्मात् प्रभवते सुखं धर्मेण लभते सर्वं धर्मसारम् इदं जगत् आत्मानं नियमैः तैः कर्षयित्वा प्रयत्नतः प्राप्तये निपुणैः धर्मः न सुखात् लभते सुखं नित्यं शुचिमतिः सौम्य चर धर्मं तपोवने सर्वं तु विदितं तुभ्यं त्रैलोक्यम् अपि तत्त्वतः स्त्रीचापलात् एतदुपाहृतं मे धर्मं च वक्तुं तव कः समर्थः विचार्य बुद्ध्या तु सुमहानुज्ञेन विचार्य बुद्ध्या तु सह अनुजेन यद्रोचते तत्कुरु माच्चिरेण इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे नवमः सर्गः सीतारामाभ्यां नमः दशमः सर्गः
वाक्यमेतत्तु वैदेह्याः व्याहृतं भर्तृभक्तया श्रुत्वा धर्मस्थितः रामः प्रत्युवाच अथ जानकी हितमुक्तं त्वया देवी श्रद्धया सदृशं वचः कुलं विपदिशन्त्या च धर्मज्ञे जनकात्मजे किं नु वक्ष्यामि अहं देवी त्वया एव उक्तम् इदं वचः क्षत्रियैः धार्यते चापः न आर्तशब्दः भवेत् इति ते च आर्ताः दण्डकारण्ये मुनयः संश्रितव्रताः मां सीते स्वयम् आगम्य शरण्यं गताः वसन्तः कालकालेषु वने मूलफलाशनाः न लभन्ते सुखं भीरु राक्षसैः क्रूरकर्मभिः भक्ष्यन्ते राक्षसैः भीमैः नरमांस उपजीविभिः ते भक्ष्यमाणाः मुनयः दण्डकारण्यवासिनः अस्मान् अभ्यपद्य इति मामूचुः द्विजसप्तमाः मया तु वचनं श्रुत्वा तेषाम् एवं मुखाच्युतं कृत्वा वचनशुश्रूषां वाक्यमेतदुदाहृतं प्रसीदन्तु भवन्तः मे ह्रीः एषा तु मम अतुला यदि ईदृशैः अहं विप्रैः उपस्थेयैः उपस्थितः किं करोमि इति च मया व्याहृतं द्विजसन्निधौ सर्वैः एव समागम्य वागीयं समुदाहृता राक्षसैः दण्डकारण्ये बहुभिः कामरूपिभिः आर्दिताः स्म भृशं राम भवान् नः तत्र रक्षतु होमकाले तु सम्प्राप्ते पर्वकालेषु च अनग दर्शयन्ति सुदुर्दशाः राक्षसाः पिशिताशनाः राक्षसैः दर्शितानां च तापसानां तपस्विनां गतिं मृग्यमाणानां भगवान् नः परमागतिः कामं तपप्रभावेण शक्ताः हन्तुं निशाचरान् चिरार्जितं न च इच्छामः तपःखण्डयितुं वयं बहुविघ्नं तपो नित्यं दुश्चरं चैव राघव तेन शापं न मुञ्चामः भक्ष्यमाणाश्च राक्षसैः तद् अर्ध्यमानान् रक्षोभिः दण्डकारण्यवासिभिः रक्षणः त्वं सह भ्रात्रा त्वन्नाथाः हि वयं वने मया च एतद्वचः श्रुत्वा काष्ण्येन परिपालनं ऋषीणां दण्डकारण्ये संश्रुतं जनकात्मजे संश्रुत्य च न शक्ष्यामि जीवमानः प्रतिश्रवं मुनीनाम् अन्यदा कर्तुं सत्यमिष्टं हि मे सदा अपि अहं जीवितं जह्यां त्वां वा सीते स लक्ष्मणा न तो प्रतिज्ञा संश्रित्य ब्राह्मणेभ्यो विशेषतः तद् अवश्यं मया कार्यं ऋषीणां परिपालनम् अनुत्तेन अपि वैदेही प्रतिज्ञाय कथं पुनः मम स्नेहाच्च सौहार्दात् इदम् उक्तं त्वया वचः परितिष्ठो अस्मि अहं सीते न हि अनिष्टः अनुशास्यते सदृशं च अनुरूपं च कुलस्य तव शोभने स धर्मचारिणी मे त्वं प्राणेभ्यः अपि गरीयसि इत्येवमुक्त्वा वचनं महात्मा सीतां प्रियां मैथिल राजपुत्रीं रामो धनुष्मान् सह लक्ष्मणेन जगाम रम्याणि तपोवनानि इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अरण्यकाण्डे 10 सर्गः सीतारामाभ्यां नमः।